download Tarang online radio app from Google Play Store. प्राणस्य मुखाद् अग्निरजायत नाभिः
या आसीदन्तरिक्षगुं शेष्णोद्योः समावर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोका अकल्पयन्न जत्पोरुखेणः विखा देवार्यज्ञमतन्वत सन्तोषासीदार्यङ्ग्रीत्मयुद्मः शरद्धवीः सप्तास्या सन्परिदयस्त्रीः सप्तसमिधः कृताः अवदनन् पूर्वकम् पशुम जन्मेन जन्यमयजन्त देवस्तानि धर्माणि प्रथमान्यासन्न देहनाकम् महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्याः संवृताः पृथिव्यैरसा च विश्वकर्मणः वर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मर्तस्य त्वमाजानमग्रे वेदाहमेतं पुरुखम् महान्तमादित्यवर्णन्तमसः परस्ताद तमेव विदित्वाति मृत्यो मे तीनान्यः पन्थाभ्युदीयते अयनाय प्रजापतिश्चरधिगर्भे अन्तरजायमान बहुधा विजायते तस्यायोनिं परिपश्यन् तस्मिन्हातस्तुर्भुवनानि विश्वा जो देवेभ्य आतप देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचा यब्राह्महे रुचं ब्राह्मण जनयन् तो देवा अग्रे तदब्रुवन्ना जस्तु वैवं ब्राह्मणो विद्यातस्य देवा आसन्वासे श्रीश्च ते लक्ष्मीश्च पत्न्या बाहो रात्रे पार्श्वे नक्षत्राणि रूपामश्विनौ व्याप्तं मा हम हैं तरंग ऑनलाइन रेडियो वर्ल्ड डाउनलोड तरंग ऑनलाइन रेडियो ऐप फ्रॉम गूगल प्ले स्टोर